कथा अमावास्यायां चन्द्रदर्शनम्। रत्नखेट श्रीनिवासदीक्षितः चोलराजस्य आस्थाने आस्थानविद्वान् इति पदे स्थितः आसीत्। सः कामाक्षी भक्तः। देवी कामाक्षी क्षणमात्रेण तस्य इच्छां पूरयति इति प्रसिद्धिः आसीत्। कदाचित् आस्थाने राजा रत्नखेटदीक्षितस्य प्रशंसां बहुधा कृतवान्। तस्य कामाक्षी भक्तेः प्रशंसा अपि कृता। एतत् असहमानः कश्चन आस्थानिकः अवदत्, अयं कामाक्षीं पूजयति इति तु सामान्यः विषयः। एतस्य अपेक्षां देवी पूरयति इत्यत्र किं प्रमाणम्? किम् अद्य रात्रौ अयं चन्द्रं दर्शयितुं शक्नुयात् इति। तच्च अमावास्यादिनम्। रत्नखेटदीक्षितः तं सकृत् दृष्ट्वा अवदत्, अद्य रात्रौ अहं चन्द्रं दर्शयितुं समर्थः इति। आस्थाने स्थिताः सर्वे तस्य मुखम् एव आश्चर्येण अपश्यन्। रात्रौ राजप्रासादस्य पुरतः सर्वेषां मेलनं निश्चितम्। राजसभां समाप्य गृहं गतः रत्नखेटदीक्षितः कामाक्ष्याः पूजायां निरतः अभवत्। तस्य भक्त्या सन्तुष्टा कामाक्षी तस्मै एकम् अङ्गुलीयकं दत्त्वा, एतत् आकाशे क्षिप, ततः चन्द्रदर्शनं भविष्यति इति अवदत्। रात्रौ राजप्रासादस्य पुरतः सर्वे सम्मिलिताः। राजा अपि उपस्थितः। रत्नखेटदीक्षितः देव्या दत्तम् अङ्गुलीयकं सर्वेषां सम्मुखे आकाशे अक्षिपत्। अनन्तरक्षणे तदेव अङ्गुलीयकं चन्द्रः इव शोभमानं जातम्। एतत् दृष्ट्वा सर्वे स्तब्धाः। अनन्तरदिने राजा तं सुवर्णसिंहासने उपवेश्य सुवर्णनाणकैः वज्रखचितहारादिभिः च सत्कृतवान्। नमस्कारः।